श्रीशनिकवचं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपनं च नीलरत्नैरलङ्कृतं ज्वालार्धमुकुटाभासं नीलकृतरतावहम् मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं दुर्भुजं गृध्रसंस्थितं सर्वपीडाहारां नृणां ध्यायेद् ग्रहगणोत्तमं शनैश्चरशिरोरक्षेन् मुखः भक्तार्तिनाशनः कर्णौ कृशाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ शेषुभुजः पातु हस्तौ नीलोत्पलप्रभा पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोर रूपवान् जानुनी पातु दीर्घो मे जंगे में मंगल प्रदा गुल्फौ गुणाकारः पातु पादौ में पंगुपादकः शर्वाणि च ममांगानि पातु भास्कर नंदना या इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामन् वाप्नुयात् इहलोके सुखी भूत्वा पठेन मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपनं च नीलरत्नैरलङ्कृतं ज्वालार्धमुकुटाभासं नीलकृतरतावहम् मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं दुर्भुजं गृध्रसंस्थितं सर्वपीडाहारां नृणां ध्यायेद् ग्रहगणोत्तमं शनैश्चरशिरोरक्षेन् मुखः भक्तार्तिनाशनः कर्णौ कृशाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ शेषुभुजः पातु हस्तौ नीलोत्पलप्रभा पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोर रूपवान् जानुनी पातु दीर्घो मे जंगे में मंगल प्रदा गुल्फौ गुणाकारः पातु पादौ मे पंगुपादकः शर्वाणि च ममांगानि पातु भास्कर नंदना या इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामन् वाप्नुयात् इहलोके सुखी भूत्वा पठेन मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपनं च नीलरत्नैरलङ्कृतं ज्वालार्धमुकुटाभासं नीलकृतरतावहम् मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं दुर्भुजं गृध्रसंस्थितं सर्वपीडाहारां नृणां ध्यायेद् ग्रहगणोत्तमं शनैश्चरशिरोरक्षेन् मुखः भक्तार्तिनाशनः
कर्णौ कृशाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ शेषुभुजः पातु हस्तौ नीलोत्पलप्रभा पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोर रूपवान् जानुनी पातु दीर्घो मे जंगे में मंगल प्रदा गुल्फौ गुणाकारः पातु पादौ में पंगुपादकः शर्वाणि च ममांगानि पातु भास्कर नंदना या इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामन् वाप्नुयात् इहलोके सुखी भूत्वा पठेन मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपनं च नीलरत्नैरलङ्कृतं ज्वालार्धमुकुटाभासं नीलकृतरतावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं दुर्जं हृदयसंस्थितं सर्वपीडाहारां नृणां ध्यायेद् ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखः भक्तार्तिनाशनः कर्णौ कृशाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ शेषुभुजः पातु हस्तौ नीलोत्पलप्रभा पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोर रूपवान् जानुनी पातु दीर्घो मे जंगे में मंगल प्रदा गुल्फौ गुणाकारः पातु पादौ मे पंगुपादकः शर्वाणि च ममांगानि पातु भास्कर नंदना या इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामन् वाप्नुयात् इहलोके सुखी भूत्वा पठेन मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपनं च नीलरत्नैरलङ्कृतं ज्वालार्धमुकुटाभासं नीलकृतरतावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं दुर्जं हृदयसंस्थितं सर्वपीडाहारां नृणां ध्यायेद् ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखः भक्तार्तिनाशनः कर्णौ कृशाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ शेषुभुजः पातु हस्तौ नीलोत्पलप्रभा पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोर रूपवान् जानुनी पातु दीर्घो मे जंगे में मंगल प्रदा गुल्फौ गुणाकारः पातु पादौ मे पंगुपादकः शर्वाणि च ममांगानि पातु भास्कर नंदना या इदं कवचं दिव्यं सर्वपीडाहरं नृणां
पठति श्रद्धायुक्तः सर्वान् कामन् वाप्नुयात् इह लोके सुखी भूत्वा पठेन मुक्तो भविष्यति। इति श्री पद्म पुराणांतर्गत श्री शनि कवचम संपूर्णम।